पुनः दर्शयतु। इह खलु अत्र एव स्थगिताः इति मन्ये पूर्वस्मिन् कक्षायाम् एतदभवत्। मौनव्याख्या तत्पूर्व उपोद्घातः भवति स्म। उपोद्घातः आमाम्, उपोद्घातः अभवद्वा? अभवत् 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 उपोद्घातः अभवत्। इदानीम् अत्रतः कर्तव्यः इति मन्ये। तर्हि मूलं श्लोकं पठामः। विश्वं तर्हि अद्य न दृष्ट्वा एव पठामः। आम् विश्वं आम् दर्पणदृश्यमाननगरी तुल्यम् निजान्तर्गतं पश्यन् विश्वं दर्पणदृश्यमाननगरी तुल्यम् निजान्तर्गतं पश्यन् आत्मनि मायया पश्यन् आत्मनि मायया बहिरिवोद्धूतम् यथा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये। श्लोकानां पठनपद्धत्या यद्यपि वयम् अर्थं जानीमः, तथापि अर्थज्ञानपद्धत्या यदि वयं श्लोकं जानीमः तदा अस्माकम् इतोपि ज्ञानशक्तिः वर्धते। अतः वयम् एतस्य श्लोकस्य अनया पद्धत्या पठामः। अर्थज्ञानपद्धतिरेषा। विश्वं दर्पणदृश्यमाननगरी तुल्यम् निजान्तर्गतं पश्यन् आत्मनि मायया बहिरिवोद्धूतम् यथा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। एतत् सर्वं विश्वं दर्पणदृश्यमाननगरी तुल्यम् इति वयं चिन्तयामः। विश्वं सर्वं
దర్పణ దృశ్యమాన నగరీ తుల్యం చింతనీయం కుతః ఇత్యుక్తే వాస్తవం న భవతి. అద్య యథా భవతి శ్వః తథా న భవతి విశ్వం. నిరంతరం పరివర్తతే. వయం దర్పణం యత్ర స్థాపయామః తస్య ప్రతిబింబం దర్శయతి. తత్ర వర్తమాన బింబస్య ప్రతిబింబం దర్శయతి దర్పణః. దర్పణః బింబం న దర్శయతి. బింబాకార సమానం ప్రతిబింబం దర్శయతి. అతః విశ్వం సర్వమపి దర్పణ దృశ్యమాన నగరీ తుల్యం ఇది వయం చింతయామః ఇది ఆచార్య శంకరాः వదంతి. తర్హి కుత్రాస్తి తద్విశ్వం ఇది పునః ప్రశ్నः. నిజాంతర్గతం బహిర్నాస్తి విశ్వం అంతరేవ అస్తి. అంతరేవ విద్యమానం విశ్వం వయం బహిరస్తి ఇతి మన్యామహే. ఏకः स्तम्भः बहिरस्ति इति मन्यामहे. अस्माकं मनसि स्तम्भः नास्ति तर्हि बहिः स्तम्भः न ज्ञायते. नेत्रे प्रथमं प्रतिबिंबं भवति. नेत्रे यदि तत् बिंबं वयं नेत्रे न पश्यामः कथं बहिः भवति. वयं साधारणतया आलोचयामः, पश्यामः. नेत्रे विद्यमानं बहिर्दृश्यते वा बहिर्विद्यमानं नेत्रे भवति वा इति एकः निरंतर संदेहः. बहिर्विद्यमानवे एव नेत्रे दृश्यते खलु इति वयं चिन्तयामः. किन्तु किञ्चित् सूक्ष्मतया आलोच्यते तर्हि आदिशंकराचार्यः अत्र उक्तवान् निजान्तर्गतं बहिरिवोद्भूतं प्रपंचः सर्वोपि भावेन उद्भूतो वा भावविरहितमेव उद्भूतं वा भावयुक्तमेव. भावः प्रथमः वा दृश्यं प्रथमं वा इति भवतां विद्यार्थिनः समूहः सर्वोपि निरन्तरं परिशीलनं कुर्यात्. अंतर्गतं भावम् इदानीं बहिः एकः वृक्षः अस्ति. वृक्षं वयं पश्यामः, किन्तु सः वृक्षो वा घटो वा पटः वा कथं ज्ञायते. अन्तः वृक्षस्य सम्बन्धं वयं न जानीमः. अंतर्वृक्षस्य सम्बन्धः न भवति, बहिर्वृक्षस्य सम्बन्धः न भवति.
शब्द अर्थ संबंधः आन्तरः एव संबंधः, बहिः संबंधः न भवति। आंतर संबंधं बहिः प्रकटयामः केवलम्। अतः निजान्तर्गतमेव अंतर्गतं विश्वं बहिरस्ति इति वयं पश्यामः, किन्तु बहिः किमपि न वर्तते। मातुलः अम्बा इति शब्दान् वयं प्रयुञ्ज्महे, यद्यपि माता अंतर्न वर्तते तर्हि कथं बहिर्भवति? अन्तः वर्तते इत्युक्ते किं? तस्य अर्थः किं भवति आचार्य? आलोचनीयमिति भवति। विश्वं दर्पण दृश्यमान नगरीतुरु, दर्पणे दृश्यते नगरं, अस्माकं नेत्ररूपेण दर्पणेन विश्वं भाति। नेत्ररूपं दर्पणं कस्य तद्दर्पणम् इति चिन्तनीयम्। निजान्तर्गतम् आत्मानमेव बहिः नेत्रद्वारा विश्वमिव वयं चिन्तयामः। विश्वम् आत्मा च भिन्नौ वा एकभूतौ वा पदार्थौ इति वयं चिन्तयामः। अतः अंतर्वर्तते एव, बहिर्वर्तते अंतरपि वर्तते। यदि वयम् इतोपि सूक्ष्मं चिन्तयामः चेत् बहिरप्यस्ति अंतरप्यस्ति, अंतर्बहिश्च तत्सर्वम्। बहिरिव बहिः उद्भूतमिव दृश्यते, यस्साक्षात् कुरुते प्रबोध समये स्वात्मानमेव। वयम् एतस्य उदाहरणम् एकं सम्यक् दत्तवान् आचार्यः। वयं स्वप्नम् अनुभवामः। स्वप्नः बहिरस्ति वा अन्तरस्ति वा अन्तः इति स्पष्टं वदति। एवम् एवमेव विश्वमपि अन्तरेव अस्ति इति वदतु। तत् कथमिति एवं निरूपयामः। विश्वमपि अन्तः एव अस्ति। किमर्थमित्युक्ते अस्माकं पञ्चेन्द्रियज्ञानद्वारा एव वयं विश्वं जानीमः, परन्तु पञ्चेन्द्रियाः अन्तर्गताः, अन्तः एव सन्ति। पञ्चेन्द्रियाणि अन्तः एव सन्ति, अन्तरेव सन्ति। ज्ञानरूपाण्येव साधनानि अपि विषयाः अपि सर्वेपि अन्तः सन्ति। इदानीं वयं चिन्तयन्तः निद्रां कुर्मः, एकं महाभूतमागतं, सः भीषयति, वयं भयं प्राप्नुमः। सद्यः किमपि कुर्मः ध्वनिम्,
आक्रन्दनम् उत्तिष्ठामः किमपि न दृश्यते। इदानीं तद् भूतं कुत्र दृष्टम्? अन्तः न दृश्यते। एवम् इदानीमपि बहिर्दृश्यते इव वर्तते, किन्तु बहिर्नास्ति। एतद् विश्वम् अन्तर्गतमेव। अतः निजान्तर्गतम् आत्मनि निजान्तर्गतं विश्वं बहिरिवोद्भूतं पश्यन् मायया पश्यति। अत्रापि माया। स्वप्ने मृतां मातरं पश्यामः, अस्माकं बाल्यजीवनं पश्यामः स्वप्ने, अस्माकम् अतीव अचिन्तितं वैभवं पश्यामः, विमानादि शून्यम् अस्माकम् आकाशगमनं स्वप्ने अनुभवामः। असिद्धं युद्धं कृत्वा विजयं प्राप्नुमः, तं विजयमपि वयं पश्यामः, किन्तु तत्र लघु आघातः कोऽपि जातः, स्वप्नः नष्टः, कुत्र गतः सः स्वप्नप्रपञ्चः? आचार्य अत्र एवमेव। एकः प्रश्नः अस्ति। कः पृच्छति इदानीं? एतत् पूरयामि, आम् तदनन्तरं करोतु। आमाम् एवं यत् साक्षात् कुरुते प्रबोधसमये स्वात्मानमेव अद्वयम्, अन्यत् किमपि नास्ति, अहमेक एव इति वयं स्वप्ने यथा वयं चिन्तयामः, एवमेव बहिर्विश्वमपि यदा सर्वं दृश्यते, प्रारब्धं विश्वं बहिः पश्यामः, अन्ते एतत् शरीरं नष्टं भवति, एतत् ज्ञानं नष्टं भवति, एतत् सर्वं विकारं वयं नष्टं पश्यामः चेत् कः तिष्ठति? अहम् एक एव अस्मि इति भावमात्रं तिष्ठति। स्वप्ने दृष्टः प्रपञ्चः सर्वोऽपि अन्ते भावमात्र इति यथा ज्ञातः, एवमेव बहिर्विद्यमानः प्रपञ्चः सर्वोऽपि भावमात्रः, बहिर्दृश्यते इव न बहिर् इति तदानीं ज्ञायते। इदानीं स्वप्नदशायां वद स्मः वयम्, अतः अस्माकं भेदं विना अभेदः अत्र किमपि न ज्ञायते। अतः एक एव यः शिष्यते सः एव आत्मा, सः एव गुरुः, सः एव दक्षिणामूर्तिः इति सामान्यतः अस्य श्लोकस्य तात्पर्यं श्रुतवन्तः। इदानीं प्रश्नान् कुर्वन्तु। महोदय नमस्कारः। मम नाम विष्णुकिरणः अस्ति। मह्यं स्वप्नस्य अवगतं, स्वप्नस्य उदाहरणम् अवगतम् अस्ति, परन्तु यदि वृक्षः भवति या न भवति, अतः अस्माकम् इन्द्रियाणि सन्ति अथवा न सन्ति, तस्य instead of that वृक्षः अस्ति खलु, वृक्षः अस्ति अहं न पश्यामः इति न चेत् वृक्षः नास्ति इति तत् कथं सत्यमस्ति? मह्यं न स्पष्टमस्ति महोदय, धन्यवादः। वृक्षः बहिरस्ति वा अन्तरस्ति वा? वृक्षः बहिरस्ति खलु। यदि बहिरस्ति तर्हि वयं नेत्रे निमीलयामः, कुत्र गतः वृक्षः?
वृक्षः तत्रैव अस्ति, तस्य बिम्बः कथं नेत्रेव अस्ति। परवचनं प्रमाणं वा स्ववचनं प्रमाणं वा स्वानुभवः प्रमाणं वा? मह्यं नेत्रः नास्ति चेत् सर्वजन अनुभवः एव प्रमाणमस्ति खलु। सत्यं सर्वजनानाम् अनुभवः भिन्नः अनुभवः एकः अनुभवः वा? यदि वृक्षः अस्ति चेत् सर्वजनानाम् अनुभवः एकमेव अस्ति। इत्युक्ते इत्युक्ते वयं बलात् बोधयामः। यस्य वाग्बलं वर्तते सः बोधयति, तदनुवदन्ति तदनुकुर्वन्ति सर्वेपि। मातुः वचनं श्रुत्वा वयं पदानि जानीमः, अर्थान् जानीमः, पदपदार्थसम्बन्धं जानीमः। एषः पदपदार्थसम्बन्धो वा सम्बन्धेन जानीमो वा ज्ञातेन पदपदार्थसम्बन्धेन सह वृक्षः वा ज्ञातेन पदपदार्थसम्बन्धेन सह पटः वा ज्ञातेन पदपदार्थसम्बन्धेन सह घटः वा कः? किञ्चित् बहिर्गच्छामः। अत्र वयं पदपदार्थसम्बन्धेन विषयान् जानीमः खलु। इदानीं वद। पदपदार्थसम्बन्धेन एव विषयान् जानीमः, ज्ञानम् अनुभवामः। तदेव अनुभवः इत्युक्ते उच्यमानः अनुभवः भवति वा अनुभव अनन्तरं वयं वदामो वा? अनुभव अनन्तरं वयं वदामः। अतः अनुभवकालः भिन्नः, वचनकालः भिन्नः। आम् सत्यं। सत्यं वा? सत्यम्। एवं चिन्तयित्वा एव अद्वैतं ज्ञातव्यं महोदय। एवं न चिन्तयामः तर्हि अद्वैतमेव न सिद्ध्यति। अवगतं वा? किञ्चित् मह्यं पठितव्यम्। इत्युक्ते विश्वं बहिरस्ति वा वृक्षः बहिरस्ति वा द्वयोः अर्थः एक एव। स्वप्ने विद्यमान सुखं बहिरस्ति वा स्वप्ने विद्यमानं दुःखं बहिरस्ति वा किं बहिरस्ति? भावेन मृतः भवति वा एकः, भावेन जायते वा, वस्तुतः जन्म वयं पश्यामो वा कस्यापि? अस्माकं जीवनमेव एकः स्वप्नः चिन्तयामः चेत् सर्वमपि एकः स्वप्नः अस्ति। तर्हि विश्वम् अन्तर्गते अस्ति, तदापि सर्वं न जायते, सर्वं भावने एव सन्ति। तदेव अत्र मुख्यः अर्थः। भवान् यं प्रश्नं कृत्वा तस्य समाधानं प्राप्तुं भवान् न शक्नोति, तस्य समाधानं भवानेव तत्।
इति निरूपयितुमेव अद्वैतम् अधीयते अस्माभिः। अद्वैतम् अध्येतव्यं वा उपदेशेन ज्ञातव्यं वा? साक्षात् ज्ञातव्यम्। साक्षात् अपरोक्षानुभवेन ज्ञातव्यम् अद्वैतम्। यद्यद् वदामः तत्सर्वमपि शब्दप्रपञ्चः, अर्थप्रपञ्चः एव। तदेव उदाहरणं, तदेव मूलं, तदेव उपमेयं, तदेव उपमानं। तदेव एकं, तदेव अनेकम् इति स्वयं यदा अनुभवामः तदा एव अस्माभिः बहिर्यद् वक्तुं शक्यते तत्सर्वं द्वैतमेव। यन्न शक्यते तदेव अद्वैतम्। अतः एतद् उदाहरणं दत्तवान् स्वप्नम्। निजान्तर्गतं पश्यन् बहिरिवोद्भूतं, निजान्तर्गतं बहिरुद्भूतमिव पश्यन्। कथं पश्यति बहिः? मायया। माया नाम का? का सा माया? एतत् सर्वं ज्ञातव्यम्। या मा सा माया। मा इत्युक्ते नास्ति इति वा? मा नाम न इत्येव अर्थः। या न सा माया। इतोपि प्रश्नाः सन्ति वा? बहु चिन्तनीयमस्ति। प्रश्न एव न कर्तव्यो वा इति न चिन्तयन्तु। अवगाहनार्थं प्रश्नः कर्तव्यः। यावच्छक्ति प्रयत्नः क्रियते समाधानार्थं, किन्तु मुख्य समाधानम् उक्तम्। अतः यतो वाचो निवर्तन्ते। अवगमनार्थम् अवान्तरप्रश्नाः कर्तव्याः। अतः एतदेव नित्यरहस्यम्। एवं श्रवणेन तर्हि किमपि कर्तव्यं नास्ति वा, किमपि साधनीयं नास्ति वा इति भ्रमः भवति। अस्तु नाम व्यवहारे भ्रमः भवति, व्यवहारे कार्याणि कर्तव्यान्येव। वस्तुतः भ्रमः नास्ति। ज्ञातम्? अत्र वयं समापयामः। बहवः भवन्तः आगतवन्तः श्रद्धां कृत्वा। सर्वेषां श्वः पुनः स्वागतम्। धन्यवादाः। धन्यवादाः। एवं लघु लघु किञ्चित् किञ्चित् शृणुमः, किञ्चित् किञ्चित् अवगच्छामः। व्याख्यातारः एतस्य विवरणकर्तारः किं वदन्ति इत्यपि वयमपि चिन्तयामः। किन्तु प्रथमम् अस्माकम् अनुभवेन अर्थः ज्ञातव्यः। अस्माकं शब्दार्थसम्बन्ध अवगाहनरूपं यद् ज्ञानमस्ति तज्ज्ञानम् अस्माभिः अनुभोक्तव्यं। तत्र लोपः भवति वा, दोषः भवति वा इति संवादेन वयं पुनः जानीमः।
विसंवादः अस्ति वा संवादः अस्ति वा? शास्त्रज्ञानमित्युक्ते शब्दार्थसम्बन्धज्ञानमेव। शब्दार्थ अवगमनमेव पारिभाषिकपदज्ञानमेव शास्त्रम्। तत् शास्त्रस्य अध्ययनम् इत्युक्ते बोधनं प्रबोधनं भवति। वस्तुतः बोधनं नावश्यकं, प्रबोधनं नावश्यकम्। इदानीं निद्रा भवति तर्हि स्वपितु सुखं भवान् अवगच्छति कः त्वम् इति। अतः उपदेशः नावश्यकः। अतः स्वानुभवैकवेद्यं तत्त्वम् अद्वैतम्। परप्रबोधनार्थं न इति अत्र समापयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखं भवेत्। ओम शान्ति शान्ति शान्ति। धन्यवादाः, नमस्काराः। धन्यवादः गुरुजी, धन्यवादः। शुभं भवतु। अवगतं वा? एवम् अवगतम्। प्रश्नादिकं श्वः प्रश्नैरेव आरभामहे। 8:30 पुनः। अस्तु, धन्यवादाः, नमस्काराः।